बोलो गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद् भागवते एकादश स्कंधे अथ पंचदशो अध्यायः। श्री भगवान उवाच। जितेन्द्रियस्य युक्तस्य जितश्वासस्य योगिनः मयि धारयतश्चेत् उपतिष्ठन्ति सिद्धयः। श्री उद्धव उवाच। कया धारणया काश्वित् कथंश्वित् सिद्धिरच्युत कति वा सिद्धयो ब्रूहि योगिनां सिद्धिदो भवान्। श्री भगवान उवाच। सिद्धयो अष्टादश प्रोक्ता धारणायोगपारगैः तासामष्टौ मत्प्रधाना दशैव गुणहेतवः। अणिमा महिमा मूर्तेर्लघिमा प्राप्तिरिन्द्रियैः प्राकाम्यं श्रुतदृष्टेषु शक्तिप्रेरणमीशिता गुणेष्वसङ्गो वशिता यत् कामस्तद्वश्यति। एता मे सिद्धयः सौम्ये अष्टावोत्पत्तिकामताः। अनुर्मिमत्त्वं देहेऽस्मिन् दूरश्रवणदर्शनं मनोजवः कामरूपं परकायप्रवेशनम्। स्वच्छन्दमृत्युर्देवानां सह क्रीडानुदर्शनं यथा संकल्प संसिद्धिर् आज्ञा प्रतिहता गतिः। त्रिकालज्ञत्वं द्वन्द्वं परचित्ताद्यभिज्ञता अग्न्यर्काम्बुविषादीनां प्रतिष्ठम्भो पराजयः। एताश्चोद्देशतः प्रोक्ता योगधारणसिद्धयः यया धारणया या स्यात् यथा वा स्यान्निबोध मे। भूतसूक्ष्मात्मनि मयि तन्मात्रं धारयेन्मनः अणिमानं वाप्नोति तन्मात्रोपासको मम। महत्यात्मन्मयि परे यथा संस्थं मनो दधत् महिमानं वाप्नोति भूतानां च पृथक् पृथक्। परमाणुमये चित्तं भूतानां मयि रञ्जयन् कालसूक्ष्मार्थतां योगी लघिमानं वाप्नुयात्। धारयन्मयि हन्तत्वे मनोवैकारिकेऽखिलं सर्वेन्द्रियाणाम् आत्मत्वं प्राप्तिं प्राप्नोति मन्मनाः। महत्यात्मनि यः सूत्रे धारयन्मयि मानसं प्राकाम्यं पारमेष्ठ्यं मे विन्दते व्यक्तजन्मनः। विष्णौ त्रयधीश्वरे चित्तं धारयेत् कालविग्रहे स ईशित्वं वाप्नोति क्षेत्रक्षेत्रज्ञचोदनां। नारायणे तुरीयाख्ये भगवच्छब्दशब्दिते मनो मय्या दधद् योगी मद्धर्मां वशितामियात्। निर्गुणे ब्रह्मणि मयि धारयन् विशदं मनः परमानन्दमाप्नोति यत्र कामो वशीयते। श्वेतद्वीपपतौ चित्तं शुद्धे धर्ममये मयि धारयञ्च वेततां याति षडूर्मिरहितो नरः। मय्याकाशात्मनि प्राणे मनसा घोषमुद्वहन् तत्रोपलब्धा भूतानां हंसो वाचः शृणोत्यसौ। चक्षुस्त्वष्टरि संयोज्य त्वष्टारमपि चक्षुषि
मां तत्र मनसा ध्यायन् विश्वं पश्यति सूक्ष्मदृक् मनोमयीषु संयोज्य देहं तदनुवायुना मद्धारणानुभावेन तत्रात्मा यत्र वै मनः यदा मन उपादाय यद् यद् रूपं बुभूषति तत्तद् भवेन्मनोरूपं मद्योगबलमाश्रयः परकायं विसंसिद्ध आत्मानं तत्र भावयेत् पिण्डं हित्वा विशेत् प्राणो वायुभूतः सडङ्घ्रिवत् पार्ष्ण्यापीड्य गुदं प्राणं हृदुरः कण्ठमूर्धसु आरोग्य ब्रह्मरन्ध्रेण ब्रह्मनीतोत्सृजेत् तनुं विहरिष्यन् सुराक्रीडे मतस्थं सत्त्वं विभावयेत् विमानेनोपतिष्ठन्ति सत्त्ववृत्तिः सुरस्त्रियः यथा सङ्कल्पयेद् बुद्ध्वा यदा वा मत्परः पुमान् मयि सत्ये मनो युञ्जन् तथा तत् समुपाश्नुते यो वै मद्भावमापन्न ईशितुर्वशितुः पुमान् कुतश्चिन्न विहन्येत तस्य चाज्ञा यथा मम मद्भक्त्या शुद्धसत्त्वस्य योगिनो धारणाविदः तस्य त्रैकालिकी बुद्धिर्जन्म मृत्युपबृंहिता अज्ञादिभिर्न हन्येत मुनेर्योगमयं वपुः मद्योगश्रान्तचित्तस्य यादृशामुदकं यथा मद्विभूतिरभिध्यायन् श्रीवत्साष्ट्रविभूषिताः ध्वजातपत्रव्यजनैः स भवेदपराजितः उपासकस्य मामेवं योगधारणया मुने सिद्धयः पूर्वकथिता उपतिष्ठन्त्यशेषतः जितेन्द्रियस्य दान्तस्य जितश्वासात्मनो मुनेः मद्धारणां धारयतः का सा सिद्धिः सुदुर्लभा अन्तरायान् वदन्त्येता युञ्जतो योगमुत्तमं मया सम्पद्यमानस्य कालक्षेपणहेतवः जन्मौषधितपो मन्त्रैर्यावतीर्ह सिद्धयः योगेनाप्नोति ताः सर्वा नान्यैर्योगगतिं व्रजेत् सर्वासामपि सिद्धीनां हेतुः पतिरहं प्रभुः अहं योगस्य साङ्ख्यस्य धर्मस्य ब्रह्मवादिनाम् अहमात्मान्तरो बाह्यो अनावृतः सर्वदेहिनां यथा भूतानि भूतेषु बहिरन्तः स्वयं तथा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां एकादश स्कन्धे पंचदशो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ षोडशो अध्यायः। श्री उद्धव उवाच त्वं ब्रह्म परमं साक्षात् अनाद्यन्तम् अपावृतं सर्वेषामपि भावानां त्राणस्थित्यप्ययुद्धवः उच्चावचेषु भूतेषु दुर्गेयं कृतात्मभिः उपासते त्वां भगवन् याथा तथ्येन ब्राह्मणाः येषु येषु च भावेषु भक्त्या त्वां परमर्षयः उपासीनाः प्रपद्यन्ते संसिद्धिं तद्वदस्व मे गूढश्चरसि भूतात्मा भूतानां भूतभावन न त्वां पश्यन्ति भूतानि पश्यन्तं मोहितानि ते याः काष्ठभूमौ दिवि वैरसायां विभूतयो दिक्षु महाविभूते तामह्यम् आख्याह्यनु
ता मह्यमाख्याह्यनुभावितास्ते नमामि ते तीर्थ पदाङ्घ्रिपद्म। श्री भगवान उवाच एवमेतदहं पृष्टः प्रश्नं प्रश्नविदाम्बर युयुत्सुना विनशने सपत्नैरर्जुनेन वै। कामः क्रोधश्च तरशश्च स्वभावोऽन्तेव शायिनाम् अहिंसा सत्यमस्तेयं कामक्रोधलोभता भूतप्रियहितेहा च धर्मो अयं सार्ववणिकः द्वितीयं प्राप्यानुपूर्व्या जन्मोपनयनं द्विजः वसन् गुरुकुले दान्तो ब्रह्माधीतचाहुतः मेखलाजनदण्डाक्ष ब्रह्मसूत्रकमण्डलून् जटिलोद्धौ तद् वासो रक्तपीठः कुशान् दधत् स्नानभोजनहोमेषु जपोच्चारे च वाग्यतः न चिच्छिद्यान् नखरोमाणि कक्षोपस्थगतान्यपि रेतो नावकिरेज्जातु ब्रह्मव्रतधरः स्वयम् अवकीर्णेव गाह्याप्सुः यथा सुस्त्रिपदीं जपेत् अग्न्यर्काचार्य गोविप्र गुरुवृद्धसुराञ्छुचिः समाहित उपासीत सन्ध्ये चायत वाग्जपन् आचार्यं मां विजानीयान् नावमन्येत कर्हिचित् नमर्त्य बुद्ध्या श्रूयेत सर्वदेवमयो गुरुः सायं प्रातरूपानीय भैक्षं तस्मै निवेदयेत् यच्चान्यदप्यनुज्ञातम् उपयुञ्जीत संयतः शुश्रूषमाण आचार्यं सदोपासीत नीचवत् यानशय्यासनस्थानैर्नातिदूरे कृताञ्जलिः एवं वृत्तो गुरुकुले वशेद भोग विवर्जितः विद्या समाप्यते यावद् बिभ्रद्व्रतमखण्डितं यद्यसौ छन्दसां लोकम् आरोक्ष्यन् ब्रह्मपिष्टपं गुरुवे विन्यसेद देहं स्वाध्यायार्थं बृहद्व्रतः अग्नौ गुरावात्मनि च सर्वभूतेषु मां परम् अपृथग्धीरुपासीत ब्रह्मवर्चस्य व्यकल्मषः स्त्रीणां निरीक्षणस्पर्श संलापक्ष्वेलनादिकं प्राणिनो मिथुनीभूतान् गृहस्थो तस्तजेत शौचम् आचमनं स्नानं सन्ध्योपासनमार्जवं तीर्थसेवा जपोस्पृश्या भक्ष्यान् सम्भाष्यवर्जनम् सर्वाश्रम प्रयुक्तोऽयं नियमः कुलनन्दन मद्भावः सर्वभूतेषु मनोवाक्काय संयमः एवं बृहद्व्रतधरो ब्राह्मणोऽग्निरुज्ज्वलन् मद्भक्तस्तीव्रतपसा दग्धकर्माशयो मलः अथानन्तरमावेक्ष्यन् यथा जिज्ञासितागमः गुरुवे दक्षिणां दत्त्वा स्नायाद् गुर्वनुमोदितः गृहं वनं वोपविशेत् प्रव्रजेद वा द्विजोत्तमः आश्रमादाश्रमं गच्छेन् नान्यथा मत्परश्चरेत् गृहार्थी सदृशीं भार्याम् उद्वहेद जुगुप्सितां यवीयसीं तु वयसा तां सर्वणामनुक्रमात् इज्याध्ययनदानानि सर्वेषां तद्विजन्मनां प्रतिगृह्योऽध्यापनं च ब्राह्मणस्यैव याजनम् प्रतिग्रहं मन्यमानस्तपस्तेजो यशोधनुदम्
अब अन्याभ्यामेव जीवेत शिलैर्वा दोषदृक्तयोः ब्राह्मणस्य हि देहोऽयं क्षुद्रकामाय नेष्यते कृच्छ्राय तपसे चेह प्रीत्यानन्तसुखाय च शिलोञ्च वृत्त्या परितुष्टचित्तो धर्मं महान्तं विरजं जुषाणः मय्यर्पितात्मा गृहे एव तिष्ठन् नाति प्रसक्तः समुपैति शान्तिम् समुद्धरन्ति ये विप्रं सीदन्तं मतपरायणं तानुद्धरिष्ये नाचिरात् आपदभ्यो नौरिवर्णवात् सर्वाः समुद्धरेत राजा पितेव व्यसनात् प्रजाः आत्मानमात्मना धीरो यथा गजपतिर्गजान् एवं विधो नरपतिर्विमानेनार्कवर्चसा विधूयेहा शुभं कृतस्नम् इन्द्रेण सह मोदिते सीदन् विप्रो बणिगवृत्त्या पन्नेरेवापदं तरेत् खड्गेन वा पदाक्रान्तो न स्ववृत्त्या कथञ्चन वैश्यवृत्त्या तु राजन्यो जीवेन मृगयापदे चरेद् वा विप्ररूपेण न स्ववृत्त्या कथञ्चन शूद्रवृत्तिं भजेद्वैश्यः शूद्रः कारुकटक्रियां कृच्छ्रान्मुक्तो न गर्ह्येण वृत्तिं लिप्सेत कर्मणा वेदाध्या स्वधा स्वाहा बल्यन्नाद्यैर्थधोदयं देवर्षि पितृभूतानि मदरूपाण्यन्वहं यजेत् यदृच्छयोपपन्नेन शुक्लेनोपार्जितेन वा धनेनापीडयन् भृत्यान् न्यायेनैवाहरेत् क्रतून् कुटुम्बेषु न सज्जेत न प्रमादेत कुटुम्ब्यपि विपश्चिन्न स्वरं पश्येत् दृष्टमपि दृष्टवत् पुत्रदाराप्तबन्धूनां सङ्गमः पान्थसङ्गमः अनुदेहं वियन्येते स्वप्नो निद्रानुगो यथा अनुदेहं वियन्तेते स्वप्नो निद्रानुगो यथा इत्थं परिमृशन्मुक्तो गृहे स्वतिथिवद्वसन् न ग्रहैरनुबध्येत निर्ममो निरहङ्कृतः कर्मभिर्गृहमेधीयैरिष्ट्वा मामेव भक्तिमान् तिष्ठेद्वनम्बोपविशेत् प्रजावान् वा परिव्रजेत् यस्त्वाशक्तमतिर्गेहे पुत्रवित्तैषणातुरः स्त्रैणः कृपणधीर्मूढो ममाहमिति वध्यते अहो मे पितरौ वृद्धौ भार्याबालात्मजात्मजाः अनाथा मामृते दीनाः कथं जीवन्ति दुःखिता एवं ग्रहाशयाक्षिप्त हृदयो मूढधीरयम् अतृप्तस्ताननुध्यायन् मृतोन्धं विशते तमः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां एकादश स्कन्धे सप्तदशो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पयेत्।